ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तदेकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासप्रकरणस्य चरमप्रकरणे अर्थात् समासाश्रयविधिप्रकरणे वयं भवामः। तत्र द्वितीयः पाठः प्रकरणस्यास्य प्रवृत्तः। तस्मिन् द्वितीये पाठे अस्माभिः घरूपकल्पचेलड्ब्रुवगोत्रमतहतेषु न्यूनैकाचो ह्रस्वः इति सूत्रस्थः विचारः समापितः। तत्र चेलडादयः ये सन्ति शब्दाः तेषु परेषु तत्र अनेकाचः ञन्तस्य भाषितपुंस्कात् यः ङी तादृशस्य ञन्तस्य ह्रस्वः भवति इति तत्र ब्राह्मणिचेली, ब्राह्मणिब्रुवा, ब्राह्मणिगोत्रा इत्यादीनि रूपाणि, ब्राह्मणिमता, ब्राह्मणिहता इत्यादीनि रूपाणि कुत्सनार्थे दृष्टानि। तत्र प्रत्युदाहरणेषु अपि विशिष्य विचाराः कृताः। प्रत्युदाहरणद्वयं किं त्रयं ञः किं तत्तातरा, भाषितपुंसकात् किम् आमलकीतरा, कुवलीतरा इति प्रत्युदाहरणपूर्वकमपि विचारः कृतः। अद्य तावत् अस्मिन्नेव क्रमे वयम् अग्रिमं सूत्रं द्रक्ष्यामः। एवञ्च तृतीयः पाठः एषः सर्वसमासान्तप्रकरणस्य भवति आरब्धः। अग्रिमं सूत्रम् एवं वर्तते। तत्र नद्याः शेषस्यान्यतरस्याम् इति साक्षात् अग्रिममेव सूत्रं, नाम अष्टाध्यायिक्रमानुरोधेनापि अग्रिममेव सूत्रं भवति नद्याः शेषस्यान्यतरस्याम् इति। तत्र अस्य सूत्रस्य पदच्छेदं यदि पश्यामः, पदविभागं यदि कुर्मः, तर्हि नद्याः इति एकं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं तद्। द्वितीयं पदं शेषस्य इति षष्ठ्यन्तं पदं तद्। ततः अन्यतरस्याम् इति तत्र सप्तमीविभक्तिप्रतिरूपकम् अव्ययम्। ततः एतावन्ति पदानि अस्मिन् सूत्रे वर्तन्ते। आहत्य त्रिपदात्मकमिदं सूत्रं, त्रीणि पदानि अत्र भवन्ति। तत्र घरूपकल्पचेलड्ब्रुवगोत्रमतहतेषु इति, ततः च ह्रस्वः, तस्मात् सूत्रात् ह्रस्वः इत्यपि अनुवर्तते। किञ्च उत्तरपदे इत्यस्य अधिकारस्तु पादस्य समाप्तिं यावदपि अस्ति इति वयं जानीमः एव। अस्तु, व्याख्याता किं कथयति तद् सकृत् पश्यामः। कथयति नद्याः शेषस्यान्यतरस्याम् उक्तादन्यः शेषः इति। नाम तत्र शेषस्य इत्युच्यते किल। तर्हि को नाम शेषः इति चेत् सर्वत्र वयं शृणुमः एतावत्पर्यन्तं यत्र कुत्रापि शेषशब्दः आयातः तत्र सर्वत्रापि अस्माभिः शेषस्य एषा विशिष्टा परिभाषा पठिता, उक्तादन्यः शेषः। आम्, सः भिन्नः विषयः यत् तत्तत्प्रकरणे यः यः विषयः उक्तः सः विषयः भिद्यते, तस्माच्च अवशिष्टः विषयोऽपि भिद्यते। अर्थात् सर्वत्रापि अष्टाध्याय्यां शेषशब्दस्य
सामान्यार्थस्तु सर्वत्र समानः, परन्तु तत्र प्रसङ्गानुरोधेन विशिष्टार्थस्तु भिद्यते। विशेषः कश्चन अर्थः सः तु भिन्नः एव भवति इति। यथा अत्र शेषपदार्थस्य शेषस्य इत्यनेन पदेन भिन्नार्थः गृह्यते, षष्ठीशेषे इत्यत्र भिन्नार्थः गृह्यते, तत्प्रसङ्गानुसारम्। अस्तु, तर्हि किं कथयति अग्रे, नाम कः विषयः उक्तः, कश्च शेषः इति तत्र अस्ति द्रष्टव्यं। कथयति, ण्यन्तस्य अनेकाचः इति पूर्वसूत्रे स्थितं वा न वा? नाम पूर्वसूत्रे कः विषयः उक्तः, कस्य ह्रस्वविधानम् उक्तम् इति चेत् ण्यन्तस्य, तत्रापि कीदृशस्य ण्यन्तस्य, यत्र भाषितपुंस्कात् ङी विहितः भवति, किञ्च अनेकात् सह स्यात् इत्यपि किल। तर्हि अनेकाचः नाम ण्यन्तस्य अनेकाचः इति पूर्वसूत्रे स्थितं, नाम पूर्वसूत्रे तादृशस्य ह्रस्वः भवति इति उक्तम्। कथयति, तदन्यत्वं नाम तस्मात् अन्यत्वं, कस्मादन्यत्वं, यन्तः वर्तते यः अनेकाच्, तस्मात् अन्यत्वं कस्य वर्तते इति चेत् कथयति, तदन्यत्वम् अनेकाचः ण्यन्तत्वाभावे, ण्यन्तस्य अनेकाच्त्वाभावेऽपि सम्भवति इति। नाम तस्मात् अवशिष्टः विषयः कः, नाम शेषः कः, शेषः सः यः तद्भिन्नः वर्तते, तस्मात् अवशिष्टः यः वर्तते। तर्हि कः अवशिष्टः इति चेत् कथयति, तदन्यत्वम् अनेकाचः ण्यन्तत्वाभावे, किल, नाम यस्य ण्यन्तत्वं नास्ति तादृश ण्यन्तत्वाभावे अनेकाच् अपि तस्मात् अवशिष्टः एव अस्ति। अत्र किञ्चित् अवधानेन बुद्धिः कर्तव्या। एवं किल, पूर्वं प्राक्तनसूत्रे ण्यन्तस्य अनेकाचः विषयः उक्तः, तस्य ह्रस्वः भवति, तस्मात् कः कः अवशिष्टः, तस्मात् कः कः शेषः अस्ति, सा चर्चा व्याख्यात्रा क्रियमाणा वर्तते। एवं किल, तर्हि तस्मात् शेषः यः अस्ति सः एकः एषः विषयः, कः अनेकात् सन् ण्यन्तः यः नास्ति। यथा अग्रे अस्माभिः पठिष्यते, लक्ष्मी इति आगमिष्यति एकः विषयः, एवं किल। तत्र लक्ष्मी इति एतादृशानां पदानां तत्र ण्यन्तत्वं नास्ति, अनेकाच्त्वं तु अस्ति, अतः सोऽपि शेषः अस्ति पूर्वम् उक्तात् विषयात्। पूर्वं तु अनेकाचः सन् सः ण्यन्तः स्यात्, अतः अनेकाचः सन् कश्चन अण्यन्तः अपि, नाम तत्र ण्यन्तत्वाभावे सत्यपि अनेकाचः अन्यत्वं भवति, तस्मात् अन्यत्वं भवति। अतः एव व्याख्यात्रा किम् उक्तं, तदन्यत्वं च अनेकाचः ण्यन्तत्वाभावे। अपि च इतोपि कस्य तदन्यत्वं वर्तते, नाम कः शेषः इतोपि भवितुम् अर्हति, तत् कथयति, ण्यन्तस्य अनेकाच्त्वाभावेऽपि सम्भवति। समीचीनं। ण्यन्तं यद् वर्तते तस्य यदि अनेकाच्त्वं नास्ति, तादृशस्यापि पूर्वम् उक्तविषयापेक्षया शेषत्वं भवति खलु। अतः अयमपि विषयः शेषकोटौ अन्तर्भवति खलु। अतः शेषपदार्थं सरलीकृत्य बोधयन्नस्ति व्याख्याता। अत्र बुद्धिः कर्तव्या। विशिष्य उदाहरणेषु स्पष्टता भविष्यति। यदि व्याख्यातुः एतां पङ्क्तिम् अवगन्तुं भवन्तः कष्टमनुभवन्ति, वस्तुतः कष्टं नानुभवेयुः, यतः एतावान् महान् भागः भवद्भिः कौमुद्याः अवगतः वर्तते इति कृत्वा नात्र क्लेशः स्यात् इति भावयामि। आम्, चिन्तनं सूक्ष्मा च दृष्टिस्तु अपेक्षिता। चिन्तनं सूक्ष्मा दृष्टिश्च तु अपेक्षिता। अस्तु, अस्तु, सूत्रार्थं पश्यन्तु। सूत्रार्थद्वारा इतोपि स्फुटः विषयः भविष्यति। किं कथयति,
तदाह किमाह अङ्यन्तनद्याः ण्यन्तस्य एकाचश्चेति इति कथयति उपरि मूले पश्यन्तु। अङ्यन्तनद्याः नाम तादृश तत्र शेषस्य नाम नद्याः शेषस्यान्यतरस्याम् इत्युक्तं खलु। तर्हि तत्र शेषत्वेन अपि अवशिष्टः यः नदीसंज्ञकः इति नद्याः इत्यपि अस्ति खलु, अतः तस्यापि परिगणनं कर्तव्यं। किं कथयति अङ्यन्तनद्याः नाम तादृशनदीसंज्ञकः वर्णः। नदीसंज्ञा च केषां भवति इति वयं जानीमः। स्त्रियाख्यौ नदी इति तत्र शब्दाधिकारे तत्सूत्रपठनसमये अस्माभिः नदीसंज्ञा स्फुटीकृता वर्तते। किमन्तानां शब्दानां नदीसंज्ञा भवति इति वयं सूत्रान् जानीमः। अस्तु, तर्हि किं कथयति अङ्यन्तनद्याः तत्र यलोपसन्धिः नाम तादृशनदीसंज्ञकः शब्दः यः ङन्तः नास्ति। समीचीनम्। ङन्तभिन्नः अपि नदीसंज्ञकः भवितुम् अर्हति खलु। ङन्तः एव नदीसंज्ञकः भवति इति नास्ति खलु। समीचीनम्। अस्तु, अङ्यन्तनद्याः ङन्तस्य एकाचश्च अपि च कः शेषः नाम तद् व्याख्यात्रापि इदमेव विषयद्वयम् उक्तम्। अतः ङन्तस्य एकाचः च पूर्वं तु ङन्तः भवेत् अनेकाच् इत्युक्तं घरूप इत्यत्र। अत्र तु शेषत्वेन एतद् विषयद्वयं लभ्यमानं वर्तते। अङ्यन्तनदीसंज्ञकम् इत्येकम् अपि च ङन्तः सन् यशब्दः अथवा यच्छब्दस्वरूपम् अनेकाच् वर्तते। समीचीनम्। अतः तस्माच्च अङ्यन्तनदीसंज्ञकशब्दात् अपि च अथवा षष्ठ्यन्तमिदम् अङ्यन्तनदीसंज्ञकं यद्वर्तते शब्दस्वरूपं तस्य अपि च ङन्तः सन् अनेकाच् वर्तते यत् शब्दस्वरूपं तस्य। घादिषु घादयः के ये प्राक्तनसूत्रे परिगणिताः के घरूपकल्पप्चेलड्भ्रुवगोत्रमतः तेषु एतेषु घादिषु तत्र परेषु इति अध्याहार्यं कुतः यतः तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्याः परिभाषायाः प्रवृत्तिरस्ति। एवं किल घादिषु ह्रस्वो वा स्यात् नाम ह्रस्वविधानं भवति विकल्पेन इत्युच्यते। एवं किल इति सूत्रार्थः। विशेषस्तु उदाहरणे भविष्यति स्फुटः। समीचीनम्। अतः सूत्रार्थः यदि स्पष्टः तर्हि इदानीम् उदाहरणस्य अवगमनाय न स्यात् क्लेशः। एवं किल किञ्च भवन्तः तत्र स्त्र्याख्यौ नदी इत्यस्य सूत्रार्थमपि जानन्ति। ईदूदन्तौ नित्यस्त्रीलिङ्गौ नदीसंज्ञकौ स्तः इति। ईकारान्तस्य ऊकारान्तस्य च तत्र नदीसंज्ञा भवति इति अस्माभिः पूर्वं विषयः स्फुटीकृत एव। समीचीनम्। अस्तु, तर्हि व्याख्याता उदाहरणे प्रविशति वा अन्यत् किमपि वदति वा पश्यामः। तदाह अङ्यन्तनद्याः ङन्तस्य एकाचश्चेति। अस्तु अस्तु अस्तु, अग्रे कथयति। उदाहरणचर्चाम् एव करोति। मूले उदाहरणं दत्तं। किं दत्तं पश्यन्तु। ब्रह्मबन्धूतरा इति खलु उक्तं। तद् उदाहरणम् इदानीं साधनीयं वर्तते। ह्रस्वविधानं विकल्पेन भवति इति उक्तमेव, अन्यतरस्याम् इति पठितमेव अस्ति इति कृत्वा। समीचीनम्। अस्तु, तर्हि अत्र यथा अस्माभिः ब्राह्मणीतरा इत्यस्य विग्रहाः पूर्वं कृताः किल,
तद्वदेव अत्रापि तत्र विग्रहः अस्माभिः अवगन्तुं शक्यते। तत्र इयम् अनयोः अतिशयेन ब्रह्मबन्धूः इत्यस्मिन् अर्थे तत्र ब्रह्मबन्धू इति शब्दात् दीर्घ ऊकारान्तात् शब्दात् द्विवचनविभज्योपपदे दर्भीयसूनौ इत्यनेन सूत्रेण तर्प् इति प्रत्ययः भवति न वा? तत्र ऊकारान्तत्वं कथं सम्भवति इति कथयति व्याख्याता। पश्यन्तु, ऊतः इति ब्रह्मबन्धुशब्दः ऊङन्तः, ऊङ् प्रत्ययः अस्माभिः स्त्रीप्रत्ययप्रकरणे पठितः। ऊतः इति सूत्रं द्वारा इत्यपि वयं जानीमः। अतः तद्विषये अपि विशेषेण वक्तव्यमिति नास्ति। ब्रह्मबन्धु इति ह्रस्व उकारान्तात् स्त्रीत्वविवक्षायाम् ऊङ् इति प्रत्ययः कृतः। अतः ब्रह्मबन्धूः इति प्रथमान्तं पदं सिद्ध्यति। तत्र च मूलशब्दः ब्रह्मबन्धू इति भवति। एवं किल? तर्हि ऊङ्तः इति ब्रह्मबन्धुशब्दः ऊङन्तः अग्रे कथयति। भाषितपुंस्कस्य इति तु न इह अनुवर्तते इति। अस्तु, भाषितपुंस्कस्य इत्यतः अग्रिमः अन्यः विचारः आरब्धः। अस्तु, तर्हि ब्रह्मबन्धू तर इति खलु स्थितिः। यतः तत्र द्विवचनविभज्योपपदे तर्वीयसूनौ इत्यनेन तर्प् इति प्रत्ययः कृतः। प्रथमान्तात् तर्प् भवति खलु। ब्रह्मबन्धू सु तर, तत्र कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा। कुतः? यतः तर्प् इति तद्धितप्रत्ययः। ततः सुब्लुक् ब्रह्मबन्धूतर इत्यवस्थायां नद्याः शेषस्यान्यतरस्याम् इत्यनेन सूत्रेण ब्रह्मबन्धू इत्यत्र विद्यमानः यः ऊकारः तस्य ऊवर्णस्य ह्रस्वत्वं विधीयते, विकल्पेन विधीयते। अतः ब्रह्मबन्धुतरा इत्यपि प्रयोगो भवति, ब्रह्मबन्धूतरा इत्यपि तत्र प्रयोगः भवति इति। नाममात्रेण या केवला ब्राह्मणी भवति तादृश्यै ब्राह्मण्यै अयं व्यवहारः क्रियते ब्रह्मबन्धुतरा अथवा ब्रह्मबन्धूतरा इति भवतु। अग्रे किं कथयति तत् पश्यामः। अग्रिमस्य उदाहरणस्य अवतरणिकां बध्नन् किञ्चित् कथयति व्याख्याता। भाषितपुंस्कस्य इति तु नेहानुवर्तते। भाषितपुंस्कस्य इति वक्तव्यं वा भाषितपुंस्कात् इति वक्तव्यं वा? भाषितपुंस्कात् इति वक्तव्यम्। अतः एतत् परिष्करणीयं। यतः घरूप् इत्यादिषु भाषितपुंस्कात् इति पञ्चम्यन्तं यथा अनुवर्तेत तन्निमित्तं तत्र पञ्चम्यन्तस्य पाठः स्त्रियाः भाषितपुंस्कादनूङ् इत्यादि सूत्रे कृतः इति अस्माभिः विस्तरेण प्रथमे पाठे तत्र शास्त्रार्थः दृष्टः आसीत्। अतः अत्रापि किं वक्तव्यमेतेन भाषितपुंस्कात् इति तु नेहानुवर्तते इति वक्तव्यम् इति अभिप्रेत्य उदाहरति। किम् उदाहरति? उदाहरणद्वयं यद्दत्तं तद् इत्थं स्त्रीतरा स्त्रीतरा। पश्यन्ति किल मूले स्त्रीतरा स्त्रीतरा इति अस्ति उदाहरणद्वयम्। आं तर्हि तत्रापि एवमेव खलु विग्रहः। इयम् अनयोः अतिशयेन स्त्री इति, नाम यस्यां स्त्रीत्वं ययोः द्वयोः तत्र महिलयोः मध्ये यस्यां स्त्रीत्वं नाम स्त्रीत्वलक्षणानि, स्तनकेशवती नारी इत्यादि लक्षणं यदस्माभिः स्त्रीलिङ्गप्रकरणे पठितं, नाम तादृशानि लक्षणानि अस्याम् अतिशयेन वर्तन्ते। तादृशस्त्री तत्र स्त्रीतरा इति वा स्त्रीतरा इति वा उच्यते यदि द्वयोः महिलयोः तत्र एकस्याः विषये एतादृशं निर्धारणं कर्तव्यं भवति तर्हि। अस्तु, तर्हि तत्र स्त्री सु
तरप् तरपः तर इति अवशिष्यते। द्विवचनविभज्योपपदे दर्भीयसुनो इत्यनेन तर इति भवति। अतः स्त्रीसूतर इत्यवस्थायां तत्र किमपि नास्ति। एतेन सूत्रेण नद्याः शेषस्यान्यतरस्यां विकल्पेन ह्रस्वः क्रियते। पश्यन्तु, स्त्री इति शब्दः भाषितपुंसकोऽपि नास्ति, समीचीनं। ण्यन्तम् अस्ति परन्तु अनेकाच् नास्ति, एकाच् एव अस्ति। अतः तदेव पूर्वं यद्यद् उक्तं घरूप इत्यत्र यदुक्तं तस्मात् भिन्नाः, तस्मात् शेषरूपाः एव अत्र विषयाः अस्माभिः साध्यमानाः वर्तन्ते, अथवा शेषरूपाणि एव उदाहरणानि साध्यमानानि वर्तन्ते। अतः स्त्रीतरा स्त्रीतरा इति तत्र विकल्पेन ह्रस्वविधानद्वारा रूपद्वयम् इदं लभ्यते। समीचीनम्। एवमेव तमपक्षे अपि वक्तुं शक्यते, स्त्रीतमा स्त्रीतमा इति। एवमेव अन्यानि अपि उदाहरणानि अत्र भवितुम् अर्हन्ति। यथा घरूपकल्प इत्यादिषु परेषु इत्युक्तं खलु। अतः नूनमेव अन्यानि उदाहरणानि अपि अत्र अस्माभिः वक्तुं शक्यन्ते। यथा पूर्वं नाम चेलटि परतः अपि उदाहरणं भवितुम् अर्हति। यथा स्त्रीचेली स्त्रीचेली, अथवा ब्रह्मबन्धुचेली ब्रह्मबन्धूचेली, सर्वत्र एवमेव अवगन्तुं शक्यते। स्त्रीब्रुवा स्त्रीब्रुवा, तत्र स्त्रीगोत्रा स्त्रीगोत्रा, स्त्रीमता स्त्रीमता, तत्र स्त्रीहता स्त्रीहता, तत्र कुत्सितानि कुत्सनैः इत्यादि कुत्सनार्थे अस्माभिः यः समासः पठितः तद्वद् अन्यानि अपि उदाहरणानि अत्र भवितुम् अर्हन्ति। अविशेषात् अत्र मूलेनोक्तानि उदाहरणद्वयमेव उक्त्वा तत्र विषयः तत्र उदाहरणप्रपञ्चनविषयः समाप्तः। यतः घरूपकल्पचेलड् इत्यस्य तत्र प्रथमं पदं घरूपकल्पचेलड्ब्रुवगोत्रमतः तेषु इति समग्रमपि अत्र अनुवर्तते इति कृत्वा समीचीनम्। आम्, तर्हि एतावान् विशेषः अस्मिन् उदाहरणे दृष्टः। अग्रे वार्तिकं किञ्चन वर्तते। व्याख्याता कथयति कृन्नद्यानेति। मूले द्रष्टव्यं वार्तिकं किम् अस्ति, कृन्नद्यान इति। भाष्ये उक्तम् अस्ति यत् सौनागवार्तिकमिदं। यद्यपि भाष्यकारेण साक्षात् नोक्तं, परन्तु महाभाष्यस्य सम्पादकैः तत्र सौनागवार्तिकमिदं व्याकरणस्य कश्चन सम्प्रदायः, सौनागसम्प्रदायः, तेषां सौनागसम्प्रदायवताम् इदं वार्तिकं भवति। यानि च वार्तिकानि भाष्यकारेण तत्र सादरं गृहीतानि सन्ति। अतः अतः किम् उच्यते, कृन्नद्यान इति। कृतसम्बद्धा नदी कृन्नदी, अथवा कृतः नदी कृन्नदी। उत्तरपदलोपि आधिक्येन युज्यते इति मम भाति। अथवा कृच्चासौ नदी च, अथवा कृदन्ता एषा नदी कृन्नदी, कृदन्ता च एषा नदी कृन्नदी इति यदि वक्तव्यं तर्हि अन्ता इति उत्तरपदलोपः तत्र द्रष्टव्यः। कृन्नद्या इति एकमेव पदं वर्तते इति हेतोः। षष्ठीविभक्तेः एकवचनान्तं तद्। निषेधः उच्यते न इत्युच्यते, नाम न भवति, किन्न भवति। तत्र नद्याः शेषस्यान्यतरस्याम् इत्यनेन सूत्रेण यदुच्यमानं वर्तते तन्न भवति इति। एवं किल। तर्हि वार्तिकस्य अर्थः कः, पश्यन्तु व्याख्यातारं। कृदन्ता या नदी, नदीसंज्ञकः
तत्र तादृशः शब्दः एवं किल, यस्य नदीसंज्ञा वर्तते अथवा यस्मिन् विद्यमानस्य कस्यचित् वर्णविशेषस्य नदीसंज्ञा वर्तते, यथा ईदन्तम् ऊदन्तं च नदीसंज्ञकं भवति इत्युक्तं खलु। अस्तु, तर्हि तत्र तादृशः शब्दः यस्य शब्दस्य नदीत्वम् अथवा यस्मिन् शब्दे नदीसंज्ञा केनचित् कृतप्रत्ययस्य कारणेन उत्पन्ना भवति, तादृशस्य शब्दस्य तत्र विकल्पः न, ह्रस्वोऽपि न, किमपि न, नाम नद्याः शेषस्यान्यदरस्याम् उक्तं खलु। ह्रस्वो नेति वाच्यम् इत्यर्थः, ह्रस्वः न इति दीर्घः एव भवति। तर्हि किं तस्य उदाहरणं, नाम किं तत् शब्दस्वरूपं यस्य नदीसंज्ञा कृतकारणेन उत्पन्ना भवति इति चेत् तत्र उदाहरणं दीयते लक्ष्मीतरेति मूले। तत्र लक्ष्मी इति यः शब्दः वर्तते खलु, सः शब्दः नदीसंज्ञकः अस्ति सत्यं, परन्तु सः शब्दः तस्य नदीसंज्ञा ङीपः कारणात् वा ङीषः कारणात् वा ङीणः कारणात् वा न सम्पन्ना वर्तते। तस्य नदीसंज्ञा तु केनचन कृतप्रत्ययकारणात् सम्पन्ना वर्तते। कुतः पश्यन्तु, अयं च विषयः अस्माभिः पूर्वम् असकृतपठितः वर्तते, कारकेषु वा स्त्रीप्रत्ययप्रकरणे वा, स्त्रीप्रत्ययप्रकरणे प्रायः। नाम लक्ष्मीशब्दस्य सिद्धिः पूर्वं पठिता वर्तते इति। किमुच्यते, लक्षेर्मुट् लक्षेर्मुट् च इति औणादिकं सूत्रं, प्रसिद्धं सूत्रम्। इति औणादिक ई प्रत्यये, इति औणादिके ई प्रत्यये एवं रीत्या विग्रहः नाम सन्धिच्छेदः द्रष्टव्यः। लक्षेर्मुट् इति औणादिके ई प्रत्यये मुडागमे च, कः धातुः, लक्षधातुः, तस्मात् औणादिकः ई प्रत्ययः भवति। केन भवति, लक्षेर्मुट् च इत्यनेन भवति। का स्थितिः जायते, लक्ष् ई अपि च तस्य ई इत्यस्य मुडागमः अपि भवति, मुटः म अवशिष्यते। का स्थितिः जायते, लक्ष् म ई मेलनेन लक्ष्मी, ततः अत्र शब्दः आयाति। ततः लक्ष्मी इति शब्दात् प्रथमाविभक्तेः एकवचने सुप्रत्ययः आयाति। सस्य ऋत्वविसर्गे सति लक्ष्मीः इति रूपं सिद्ध्यति। सोः लोपस्तु न भवति, नदी गौरी इत्यादिवत् सोः लोपस्तु न भवति। कुतः, यतः ञन्तात् अयं सुः न लब्धः। हल्ङ्यादिना तु तदैव लोपः कर्तुं शक्यते यदि ञन्तात् विहितः भवति सुप्रत्ययः। अतः कथयति, औणादिके ई प्रत्यये मुडागमे च लक्ष्मीशब्दः कृदन्तः इति भावः। अतः कृदन्तः अस्ति, परन्तु ईकारान्तः अपि अस्ति। ईकारान्तत्वात् यूस्त्र्याख्यौ नदी इत्यनेन सूत्रेण नदीसंज्ञा अस्य वर्तते, नदीसंज्ञा वर्तते, परन्तु एषा नदी कृदन्ता वर्तते। कृतप्रत्ययः अन्ते अस्ति इति कृत्वा कृन्नद्याना इति वार्तिकद्वारा तत्र ह्रस्वस्य निषेधः उच्यते। अतः अनयोः तत्र अनयोः इयम् अतिशयेन लक्ष्मीः इति विग्रहे सति प्रयोगः तत्र लक्ष्मीतरा इत्येव भवति, न तु लक्ष्मीतरा इति ह्रस्वयुक्तं रूपं न भवति। अतः अत्र जागरूकैः भाव्यम्। एवम् अत्र एकमुदाहरणं दत्तं। भवन्तः यदि एतादृशीं नदीं
इतोपि पश्यन्ति यस्याः नद्याः तत्र सम्पादनं केनचित् कृतप्रत्ययस्य कारणेन जायमानं भवति तर्हि उदाहरणान्तरमपि नूनमेव अर्हति भवितुं तत्र। अस्तु, आम्, अग्रे पश्यामः। एतावान् विशेषः एतत् सूत्रगतः। इदानीम् अग्रिमं सूत्रम् अस्ति अस्माभिः द्रष्टव्यम्। अग्रिमं सूत्रं वर्तते उगितश्च इति। एतस्य सरूपं सूत्रमेकम् अस्माभिः स्त्रीप्रत्ययप्रकरणे स्मृतं, शब्दाधिकारप्रकरणे च पठितम् आसीत्। उगितश्च, उगिदन्तात् प्रातिपदिकात् स्त्रियां ङीप् स्यात् इति। तत्तु सूत्रं भिन्नम्, इदञ्च सूत्रं भिन्नं। तदेव स्थानभेदात् अर्थभेदः। पदच्छेदं पश्यन्तु। उगितः इति एकं पदं, पञ्चम्यन्तं, पञ्चम्याः विभक्तेः एकवचनान्तं। च इति अव्ययपदं भवति। समासः क्रियते कथम्? उक् इत् यस्य सः उगित्, तस्मात् बहुव्रीहिः इत्यस्ति। ततः अत्र अनुवर्तनं भवति नद्याः शेषस्यान्यतरस्याम् इत्यस्मात् सूत्रात्। नद्याः इत्यनुवर्तते, अन्यतरस्याम् इत्यपि अनुवर्तते। घरूपकल्पप्चेलड् पूर्वगोत्रमतः तेषु इत्यस्यापि अनुवर्तनं वर्तते। तत्र घरूप इत्यादिसूत्रादेव ह्रस्वः इत्यनुवर्तते। उत्तरपदे इत्यस्य अधिकारस्तु वर्तते एव। सूत्रार्थविचारः व्याख्यात्रा न स्पृष्टः, मूलकृता स्पष्टतया उक्तः इति कारणात्। अतः अस्माभिः मूले एव सूत्रार्थः द्रष्टव्यः। किं कथयति पश्यन्तु। उगितः परा या नदी, समीचीनं। उगिदन्तं यत् प्रातिपदिकं, तस्मात् परा या नदी। नदी का इति चेत् यू स्त्र्याख्यौ नदी, समीचीनं। तदन्तस्य घादिषु ह्रस्वो वा स्यात् इति। नाम तादृशनद्यन्तस्य घादिषु, घादयः के ये घरूप इत्यत्र पठिताः, एवं किल। तर्हि तादृश्याः नद्याः या नदी उगिदन्तात् परा भवति, नाम नदीसंज्ञकः कश्चन वर्णविशेषः, अपि च तदन्तस्य शब्दस्य, नाम तादृशी नदी, नदी संज्ञकवर्णः यस्य प्रातिपदिकस्य अन्ते वर्तते, तदन्तस्य घादिषु ह्रस्वः विकल्पेन भवति इत्यर्थः। समीचीनम्। उदाहरणं वर्तते विदुषितरा इति। तर्हि विदुषितरा इत्यस्य सिद्धिः कर्तव्या वर्तते। तत्रादौ विदुषी, नाम अत्र विग्रहः कथं कर्तव्यः? इयम् अनयोः अतिशयेन विदुषी इति, एवं खलु, एवं विग्रहः कर्तव्यः। तर्हि तत्र विदुषी सु इति प्रथमान्तात् प्रातिपदिकात् तरप्रत्ययः क्रियते। केन? द्विवचनविभज्योपपदे तरबीयसुनौ इत्यनेन सूत्रेण। तर्हि किमवशिष्यते? विदुषी तरा इति आयाति। नाम तदेव तद्धितान्तत्वात् कृत्तद्धितसमासाश्च इत्यनेन लोपे कृते विदुषी तरा इति लभ्यते। विदुषी तरा इत्यवस्थायां
विदुषी इत्यत्र विद्यमानः यः ई वर्णः तस्य ह्रस्वः कर्तव्यः अस्माभिः। विदुषितरा इति रूपं साधनीयं, परन्तु विदुषी इति शब्दः तत्र नदीसंज्ञकः अस्ति, परन्तु अत्र नदीसंज्ञकः यः अस्ति वर्णः ई इति, किं सः उगिदन्तात् परतः अस्ति वा इति परिशीलनीयं वा न वा? परिशीलनीयं यदि, तर्हि विदुषी इत्यस्य रूपसिद्धिः सूक्ष्मतया द्रष्टव्या वा न वा? द्रष्टव्या। तर्हि पश्यामः। अस्तु, कथयति व्याख्यातारं पश्यन्तु। विदेश्चतुर्वसुः इति वसुप्रत्ययः। कः अर्थः? नाम विदधातुः विहितः। इदं सूत्रं पठितं वा इति, क्व विद्वान् इत्यत्र पठितं वा अथवा पठिष्यते वा इति। अस्तु, तर्हि विद्वस् शब्दसाधनवेलायां पठितम् इति भाति शब्दाधिकारे। अस्तु, विशेषेण विशेषजिज्ञासायै भवन्तः द्रष्टुं शक्नुवन्ति, अन्वेष्टुं शक्नुवन्ति। वयं प्रकृतिविचारं कुर्मः। आम्, विदधातुः वर्तते, ज्ञानार्थादिषु धातुषु भवति, ज्ञानादिषु अर्थेषु भवति। ततः तत्र प्रत्ययः विधीयते, शत्रुप्रत्ययः। समीचीनं। विद् शत्रु। ततः सूत्रम् अस्ति एतत् किं? विदेश्चतुर्वसुः इत्यनेन सूत्रेण तस्य शत्रुप्रत्ययस्य स्थाने वसु इति आदेशः क्रियते। एवं किल? वसु इति अस्ति उगित्। कुतः? यतः वसु इत्यत्र विद्यमानः यः उवर्णः तस्य तत्र उपदेशे जनुनासिक इत्यनेन इतसंज्ञा भवति, लोपः भवति। अतः वसु इति इत्यस्य उगित्वं वर्तते। तर्हि विद् शतुः समग्रस्य स्थाने, शतुः अर्थात् शत्रु इति प्रत्ययस्य सर्वस्यापि स्थाने तत्र वसु इति आदेशः विधीयते। तर्हि का स्थितिः जायते? विद् वसु। वसु इत्यस्य उकारस्य इतसंज्ञा भवति इत्युक्तमेव। अतः किम् अवशिष्यते? विद् वस्, विद्वस् इति लभ्यते। समीचीनम्। अतः तत्र यद्यपि वसु इति यस्य स्थाने विहितः सः अपि उगिदेव। कः? शत्रु इति। यतः तत्र विद्यमानः यः ऋवर्णः तस्यापि इतसंज्ञा भवति खलु। अतः तस्य उगिद्धर्मः अपि स्थानिवद्भावेन वसु इत्यत्र आयाति। वसु इत्यत्रापि विद्यमानः यः उकारः सोऽपि उगित्, तस्यापि लोपः भवत्येव खलु। अतः उगिदन्तत्वम् अस्य वर्तते। समीचीनं। तर्हि अत्र विद्वस् इति यः शब्दः लब्धः वर्तते सः उगित् वर्तते इति कृत्वा तत्र उगितश्च इति, नाम स्त्रियाम् इति अधिकारे पठितेन उगितश्च इत्यनेन सूत्रेण तत्र ङीप् भवति स्त्रीत्वविवक्षायां। का स्थितिः जायते? विद्वस् ई इति भवति। समीचीनं। विद्वस् ई इत्यवस्थायां तत्र वसोः सम्प्रसारणम् इत्यनेन सूत्रेण तत्र विद्वस् इत्यस्मिन् शब्दे यः वस् इति भागः वर्तते तस्य सम्प्रसारणं भवति। तत्रापि इज्ञणः सम्प्रसारणम् इति नियमबलात् यः तत्र वर्तते यण्, कः? व इति, तस्य वकारस्य स्थाने तत्र इक् इति सम्प्रसारणं भवति। तच्च यथासङ्ख्यम् अत्र विद्यमानस्य वकारस्य स्थाने उ इति सम्प्रसारणं भवति। तर्हि किं लभ्यते? विद् उ, वकारोत्तरवर्ति अकारः तथैव तिष्ठति खलु। विद् उ आ स, ततः सम्प्रसारणाच्च इत्यनेन पूर्वरूपं भवति। नाम
उ अ अनयोः पूर्वरूपमेव भवति, नाम उ इत्येव भवति। का स्थितिः जायते? विद् उ स विदुस् इ इति भवति। ततः अत्र आदेशप्रत्यययोः इत्यनेन सूत्रेण सकारस्य स्थाने षत्वं भवति। विदुष् इ विदुषी, ततः सुप्रत्ययः आयाति, हल्ग्यादिना तस्य लोपः भवति, विदुषी इति रूपं सिद्ध्यति। तर्हि मन्ये रूपश्रवणवेलायां भवद्भिः सर्वत्र अवधानं कृतम्। अवधानाय यदि क्लेशः भवतां जातः तर्हि भवद्भिः विलिख्य एषा प्रक्रिया दृष्टा इति अहं भावयामि। अथवा भवतां स्पष्टः अयं विषयः स्यात्। कुतः? यतः विद्वत्शब्दविषये अस्माभिः विस्तरेण तत्र शब्दाधिकारे चर्चा क्रियते, अतः अत्र विषयावगमनं तथा न क्लेशाय। समीचीनम्। एवं तर्हि तत्र यू स्त्र्याख्यौ क्षन्तव्यः। का स्थितिः अस्ति? विदुषी इति लब्धं किल? विदुषी इत्यत्र अस्माभिः दृष्टं यत् यः तत्र नदी, नाम या नदी तत्र अस्माभिः दृश्यते, का नदी दृश्यते? उगितश्च इत्यनेन सूत्रेण विहितः यः ङी, तस्मात् अवशिष्टः कः? ई इत्यस्य अथवा ईकारान्तस्य भवति नदीसंज्ञा। समीचीनम्। अतः अत्र नाम तत्र अस्माभिः विद्वस् इति उगिदन्तात् शब्दात् अत्र नदी विहिता वर्तते, नाम ङी इति प्रत्ययः विहितः वर्तते, यस्मात् नदीसंज्ञकः इ इति वर्णः लभ्यते। अतः सूत्रार्थं पश्यन्तु अधुना। नाम अत्र पठ्यमानस्य उगितश्च इति सूत्रस्य अर्थं पश्यन्तु। किमुच्यते? उगितः परा या नदी। तर्हि अत्र विद्वस् इति उगित्यः आसीत्, तस्मात् परतः अस्माभिः ङी विहितः। अतः तदन्तस्य, नाम तादृशनदीसंज्ञकः इ इति वर्णः यस्य अन्ते वर्तते, कस्य अन्ते वर्तते? विदुषी इत्यस्य अन्ते वर्तते। अतः तदन्तस्य घादिषु परतः विकल्पेन ह्रस्वः भवति इत्युच्यते। अतः विदुषी इत्यत्र विद्यमानः यः इ इति वर्णः नदीसंज्ञकः, तस्य ह्रस्वः भवति। अथवा तदन्तस्य, सः कस्य अन्ते वर्तते? विदुषी इत्यस्य अन्ते वर्तते इति कृत्वा ह्रस्वः भवति। अतः तत्र ह्रस्वद्वारा विदुषितर इति लभ्यते। अदन्तत्वाट्टापि सति विदुषितरा इति भवति प्रयोगः सिद्धः। समीचीनम्। व्याख्याता किं किम् उक्तवान् पश्यामः। विदेः शत्रुवसुः इति वसुप्रत्ययः उगिदन्तम् इदम् अस्तु। अनेकाच्त्वात् नद्याः शेषस्यान्यतरस्याम् इति अप्राप्तेरिदम् इति भावः। समीचीनम्। अनेकाच्त्वात् नाम अनेकाच्त्वं वर्तते, कस्य? विदुषी इत्यस्य। एवं किल? अतः नदीसंज्ञकः यः वर्तते अनेकाच्, तस्य तु ह्रस्वविधानं नद्याः शेषस्यान्यतरस्याम् इत्यनेन न क्रियते। अवधानेन पश्यन्तु, तत्र सूत्रार्थं किमुक्तम्? अज्ञन्तनद्याः ञन्तस्य एकाचः, न तु ञन्तस्य अनेकाचः। विदुषी शब्दस्तु ञन्तः सन् अनेकाच् वर्तते। अतः नद्याः शेषस्यान्यतरस्याम् इत्यनेन विकल्पेन ह्रस्वः न प्राप्तः, अतः उगितश्च इति आरम्भः। किञ्च घरूपकल्पपि इत्यनेन तु तत्र नित्यम् एव, नित्यतया एव ह्रस्वः स्यात्। यतः विद्वत्शब्दः भाषितपुंसकोऽपि वर्तते, किञ्च अत्र ञन्तोऽपि वर्तते। विदुषी शब्दः अनेकाच् अपि वर्तते। अनेकाचो न्योनेकाचो ह्रस्वः इत्युक्तं खलु, परन्तु तेन नित्यतया स्यात्। नित्यतया ह्रस्वः अत्र नापेक्षितः।
अत्र विकल्पेन ह्रस्वः अपेक्षितः, अतः उगितश्च इत्यस्य सूत्रस्य अस्ति तत्र अपेक्षा। एवं किल? एवं तर्हि ह्रस्वपक्षे रूपं साधितम्। इदानीं पक्षद्वयं खलु, पक्षद्वयं नाम ह्रस्वः विकल्पेन भवति, एकस्मिन् पक्षे ह्रस्वः भवति, अपरस्मिन् पक्षे ह्रस्वो न भवति इति किल। तर्हि तत्र ह्रस्वाभावपक्षे का गतिः तत् कथयति। व्याख्याता कथयति विद्वत्तरेति, मूले द्रष्टव्यं विद्वत्तरेति कुत्र आगतम्? अस्तु, विदुषितरा इत्यतः अग्रे पङ्क्तिं पश्यामः, स्वयमेव विद्वत्तरा इति लप्स्यते। कथयति ह्रस्वाभावपक्षे तु, नाम यस्मिन् पक्षे ह्रस्वो न भवति तत्र तु तसिलादिष्वा कृत्वसुचः इति पुंवत् इति। भाषितपुंस्कत्वं वर्तते खलु विद्वत्शब्दस्य, अतः पक्षे तत्र ङीप् न तिष्ठति इत्यर्थः। कुतः? नाम ह्रस्वं विहितम्, एकस्मिन् पक्षे ह्रस्वः विहितः, अवशिष्टे पक्षे तु तत्र ङीपः स्थित्यर्थम् अवकाशः एव नास्ति। कुतः? तसिलादिष्वा कृत्वसुचः इति यत् सूत्रम् अस्माभिः बहुव्रीहिप्रकरणे तत्र पुंवद्भावविधायकं पठितं, तेन अत्र पुंवद्भावः भवति। तत्र तरपः अपि परिगणनं कृतम् आसीत्, अतः तरपि परतः अत्र पुंवद्भावे सति तत्र तेन पुंवद्भावः अत्र सम्पन्नः भवति इति। एवं किल? अतः पुंवद्भावः यदि जातः तर्हि ङीपः निवृत्तिः भवति। समीचीनं। तर्हि ङीपः निवृत्तौ सत्यां तत्र विद्वस् इत्येव मूलशब्दः तत्र अवशिष्यते। समीचीनं। तदेव तर्हि तदेव नाम पूर्वं या प्रक्रिया अस्माभिः पठिता, तत्र ङिप्रत्ययः सम्प्रसारणं, अपि च षत्वादिकं, नाम विदुषी इत्यत्र ङीपः अभावे तादृशस्य रूपस्य श्रवणम् अपि न भवति। विद्वान् इत्यत्र मूलशब्दः यः भवति विद्युत्, तस्य एव तत्र श्रवणं भवति इत्यर्थः। एवं किल? अतः तत्र विद्वत्तरा इति प्रयोगः सिद्ध्यति पुंवद्भावेन। पुंवद्भावद्वारा तत्र मूलशब्दः नाम विदुषी इति न, तस्य मूलशब्दः यः भवति तस्य एव परिगणनं भवति, स च शब्दः भवति विद्वस् इति। तर्हि स्थितिः का जायते? विद्वस्तरा। विद्वस्तरा इत्यवस्थायां तत्र वस्सु स्रंसु ध्वंसनुडुहान्दः इति किञ्चन सूत्रं, तेन सूत्रेण सकारस्य स्थाने दकारः भवति। विद्वद्तरा इति। विद्वद्तरा इत्यवस्थायां दकारस्य खरिच इत्यनेन सूत्रेण चर्तोद्वारा तकारः लभ्यते, अतः विद्वत्तरा इति रूपं सिद्ध्यति इत्यर्थः। एवं किल? अस्तु, अत्र कश्चन विचारः उच्यमानः वर्तते। वृत्तिकारस्य खण्डनं क्रियमाणं वर्तते। वृत्तिकारो नाम काशीकाकारः। कथयति, अस्तु, व्याख्याता किमपि अन्यत् तु न उक्तवान् इति पश्यामः। विद्वत्तरेति पुंवत्वे, पुंवत्वे ङीपो निवृत्तौ विद्वत्तरेति रूपमित्यर्थः। एवं किल? पुंवत्वे सति ङीपः निवृत्तिः भवति, विद्वत्तरा इति प्रयोगः सिद्ध्यति। स च प्रयोगः अस्माभिः साधित एव। अस्तु, अग्रे इदानीमत्र कश्चन विशेषः। विशेषो नाम वृत्तिकारस्य खण्डनं दीक्षितेन क्रियमाणम् अस्ति। तत् खण्डनं किमर्थं क्रियमाणम् अस्ति तद्वयं पश्यामः, अवगच्छामः। विषयम् अवगन्तुं यत्नं कुर्मः। किमुक्तं? व्याख्याता किं कथयन्नस्ति अग्रे?
तन्निर्मूलमिति। अर्थात् मूले द्रष्टव्यम् अस्माभिः, कुत्र आगतमिदम्। अस्तु, अग्रे पठनीयं। विद्वत्तरा एतस्मात् अनन्तरं मूलवाक्यं पठनीयं। किमुक्तं? वृत्त्यादिषु नाम तदेव काशिकाग्रन्थादिषु, काशिकायां तथा उक्तमिति। वृत्त्यादिषु विदुषीतरा इत्यप्युदाहृतं, विदुषीतरा इत्यपि प्रयोगः उदाहृतः इति कथयति। तन्निर्मूलं तन्न युज्यते। कुतः? नाम तत्र भाष्यविरुद्धम् अस्ति तत् इति कथयन् अस्ति। भाष्यविरुद्धं कथमस्ति इति व्याख्याता स्पष्टीकुर्वन् अस्ति। तन्निर्मूलं नाम पुंवत्वस्य दुर्वारत्वादिति भावः। नाम तत्र पुंवत्वं भवत्येव इत्यर्थः। नाम तसिलादिष्वा कृत्वसूचः इत्यस्य सूत्रान्निवृत्तिः न भवति, तस्य प्रवर्तनं भवत्येव इति। तर्हि तत्र कथयति अग्रे व्याख्याता, विद्वच्छ्रेयसोः पुंवत्वं न वक्तव्यम् इति वृत्तिः। नाम तत्र एवं रीत्या किञ्चन वार्तिकं पठितम् अथवा किञ्चन वचनं पठितं। विद्वच्छ्रेयसोः पुंवत्वं न वक्तव्यं नाम विदुषी इत्यत्र यः पुंवद्भावः प्राप्यते सः न वक्तव्यः इति। तसिलादिष्वा कृत्वसूचः इत्यनेन यः पुंवद्भावो भवति सः न वक्तव्यः इति वृत्तिः इति कथयति। परन्तु वचनमिदं भाष्य अदृष्टत्वात् उपेक्ष्यम् इति भावः। नाम भाष्ये इदं वचनं न दृश्यते काशिकाकारेण यदुक्तम् अथवा वृत्तिकारेण यदुक्तम्, अतः इदं वचनम् उपेक्ष्यम् इति उच्यते। एवं किल? अतः कथयति अत्रोगितः पराया नदी। अस्तु अग्रे अन्यः विचारः। अस्तु, इदानीं खण्डनं यत् कृतं तत् पश्यामः। नाम भाष्ये इदं वचनं न दृश्यते, परन्तु अत्र अहं किञ्चित् वक्तुम् इच्छामि। तत्र एतद् यद् उच्यमानम् अस्ति एतेन व्याख्यात्रा, नाम विद्वच्छ्रेयसोः पुंवत्वं न वक्तव्यम् इति। काशिकायाम् एवं रीत्या वचनं नास्ति। काशिकायां वचनं किञ्चित् भिन्नम् अस्ति। तत् कथम् अस्ति तत् शृण्वन्तु। पुंवद्भावोऽप्यत्र पक्षे वक्तव्यः इति अस्ति काशिकायाः वचनम्। एषः व्याख्याता अथवा व्याख्यातुः समये तत्र काशिकायाः एतादृशः अपि पाठः स्याद् वा न ज्ञायते, परन्तु मया तु काशिकायाः प्रायः चतुर्विधाः पाठाः, मम हस्ते एव चतुर्विधाः पाठाः वर्तन्ते, साफ्ट् रूपेण हार्ड् रूपेण वा। तेषु विधेषु अपि पाठेषु एवं पाठः न दृष्टः, यथा एषः वदन्नस्ति। कः? विद्वच्छ्रेयसोः पुंवत्वं न वक्तव्यम् इति नास्ति काशिकायाम् उक्तं। काशिकायां किम् उक्तमस्ति? पुंवद्भावोऽप्यत्र पक्षे वक्तव्यः। नाम सः पुंवद्भावस्य निषेधं न कुर्वन्नस्ति। नाम पुंवद्भावः अपि वक्तव्यः, परन्तु पुंवद्भावे अपि अत्र विकल्पः कर्तव्यः। तर्हि तसिलादिष्वा कृत्वसूचः इत्यनेन यः पुंवद्भावः सः विकल्पेन यदा भविष्यति, नाम यस्मिन् पक्षे यदा सः पुंवद्भावः करिष्यते तदा तत्र किं करिष्यते? नाम विदुषीतरा विद्वत्तरा इति प्रयोगः तु लप्स्यते एव, परन्तु पुंवद्भावस्य विकल्पद्वारा तत्र विदुषीतरा इत्यपि एकं रूपं तृतीयं लप्स्यते, यत्र दीर्घस्य इकारस्य श्रवणं भविष्यति इति कथयति काशिकाकारः। विद्वत्तरा इति प्रयोगः न भवति इति नास्ति वस्तुतः, परन्तु मूलकारेण अत्र दीक्षितेन विवेचनं सम्यगेव कृतं। नाम वृत्त्यादिषु विदुषीतरा इत्यपि उदाहृतं। नाम अपि नाम तत्र विदुषितरा इत्यपि अस्ति एव, नाम ह्रस्वयुक्तम् उदाहरणमपि अस्ति एव। विद्वत्तरा इत्यपि तेन अनुमतं, परन्तु विदुषीतरा इति तत्र पुंवद्भावरहितः अपि प्रयोगः भवति इति काशिकाकारेण उक्तः विषयः। सः विषयः भाष्ये न दृश्यते इति कथयति दीक्षितः। अतः तन्निर्मूलं, तस्य मूलं यत्किमपि नास्ति इति एतेन उच्यते।
परन्तु तत्र केचन अंशाः तादृशाः भवन्ति ये भाष्ये नापि दृश्यन्ते तथापि एतैः नव्यैः स्वीक्रियन्ते। तादृशस्थाने नाम कुतः इदानीम् उदाहरणाय पूर्वमेकः पद्मनाभः इति रूपम् अस्माभिः साधितं भवन्तः स्मरेयुः। तस्य युक्तिः भाष्ये नास्ति, काशिकायां युक्तिः दर्शिता अस्ति। भाष्ये तद् क्वापि तथा वचनत्वेन न पठितं, नाम तस्य रूपसिद्धिविषये भाष्ये नोक्तं, काशिकायां तत्र वर्तते। अतः एतैः नव्यैः पद्मनाभः इति प्रयोगः काशिकायां यथा उक्तः स्वीकृतः। न यद्यपि प्रयोगः सः दृश्यमानः स्यात्, नाम वाङ्मये दृश्यमानः स्यात्, अतः एव स्वीकृतः, तदङ्गीकुर्मः। परन्तु काशिकाकृतः वचने इतोपि अनुसन्धानं खलु कर्तव्यं। कदाचित् काशिकाकृतात् सः प्रयोगः क्वचित् दृष्टः स्यात्, अतः एव सः उक्तवान्। नाम भाष्ये किं सर्वोपि विषयः उक्तः इति अस्ति वा? नास्ति खलु। बहूनि तु सूत्राणि न व्याख्यातानि सन्ति। यानि सूत्राणि न व्याख्यातानि सन्ति तानि तत्र भवन्तः कम् अनुसरन्ति इति चेत् काशिकाकारमेव अनुसरन्ति किल। अतः साक्षात् निर्मूलम् इति तत्र वचनस्य विधानं तु चिन्तनीयमेव भवति। अस्तु, तदीयः विचारः, तन्मतानुसारं तु अस्माभिः ग्रन्थः अत्र पठनीयः एव। अस्तु, यत्र स्वयम् एषः भाष्यविरुद्धं कथयति तत्र नागेशः एतं सम्यक्तया पश्यति इत्यपि वयं जानीमः। भवतु नाम। तर्हि व्याख्यात्रा किमुक्तं, परन्तु वचनमिदं भाष्य अदृष्टत्वात् उपेक्ष्यम्। अत्र व्याख्याता एव चिन्तनीयः। यद्मया उक्तं विद्वच्छ्रेयसोः पुंवत्वं न वक्तव्यम् इति पाठः कुत्र वर्तते इति द्रष्टव्यं। विकल्पस्य विषये चर्चा क्रियते काशिकाकारेण तु, तेन तु पुंवद्भावोऽप्यत्र पक्षे वक्तव्यः इति वचनम् उक्तं। विद्वच्छ्रेयसोः पुंवत्वं न वक्तव्यम् इति क्व उक्तं क्व न उक्तम् इति तु न ज्ञायते, द्रष्टव्यम्। अस्तु, अग्रे कथयति, अत्र उगितः परा या नदी इति मूलं, नाम मूले उक्तं खलु, सूत्रार्थः या उक्तः किल, उगितः परा या नदी इति मूलं वर्णयोः एव नदीसंज्ञेति मताभिप्रायकम् इति। तत्र यूस्त्र्याख्यो नदी इत्यत्र विचारः क्रियते खलु। कः विचारः नाम, तत्र केवलयोः वर्णयोः अपि संज्ञा स्वीक्रियते। नाम ईकारस्य ऊकारस्य इत्यनयोः अपि संज्ञा स्वीक्रियते, तदन्तानामपि संज्ञा स्वीक्रियते। एवं किल। नाम एते ईवर्णः ऊवर्णश्च, दीर्घ ईवर्णः ऊवर्णश्च येषाम् अन्ते भवति तेषामपि नदीसंज्ञा भवति, केवलयोः वर्णयोः अपि नदीसंज्ञा भवति। अतः अत्र यः सूत्रार्थः कृतः मूले, उगितः परा या नदी इति मूलं यद्वर्तते, किं कथयति, अत्रोगितः परा या नदी इति यद् मूलं, नाम इति मूले यः सूत्रार्थः कृतः, वर्णयोः एव नदीसंज्ञा इति मताभिप्रायकम्। नाम वर्णयोः एव नदीसंज्ञा भवति इति मतं पुरस्कृत्य तत्र एवं रीत्या उक्तम्। अयं च विषयः यूस्त्र्याख्यो नदी इति सूत्रपठनसमये चर्च्यते। अस्तु, इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। अस्तु, इदानीम् अस्माभिः अग्रिमं सूत्रम् अस्ति प्रवेष्टव्यम्। अग्रिमं सूत्रं भवति एवं, हृदयस्य हृल्लेखयदण्लासेषु इति। तत्र 50 सूत्रं भवति अस्य पादस्य। इतः पूर्वम् अस्माभिः उगितश्चेति 45 सूत्रं तत् पठितम्। इतः नाम अग्रे 5 सूत्राणि विहाय, 5 सूत्राणि विहाय अग्रिमं सूत्रं, नाम 5 सूत्रेभ्यः परं यद्विद्यमानं सूत्रं वर्तते हृदयस्य हृल्लेखदण्डासेषु, तस्य सूत्रस्य विषये अधुना उच्यते।
मध्ये यानि सूत्राणि सन्ति तानि अस्माभिः तेषु कानिचन सूत्राणि अस्माभिः तत्र बहुव्रीहिसमासप्रकरणे पठितानि। कथं क्रमः वर्तते इत्येत् उयितश्च एतदनन्तरम् आन्महतः समानाधिकरणजातीययोः तत्पुरुषप्रकरणे पठितं तत् सूत्रं। ज्येष्ठनः सङ्ख्यायां बहुव्रीह्यशीत्योः इत्यपि तत्पुरुषप्रकरणे पठितं। त्रेस्त्रयः इत्यपि तत्पुरुषे पठितं। विभाषा चत्वारिंशत् प्रभृतौ सर्वेषाम् इत्यपि तत्पुरुषे पठितं। ततः मध्ये विद्यमानानि सर्वाणि अपि सूत्राणि अस्माभिः पठितानि वर्तन्ते। ततः हृदयस्य हृल्लेखे इत्यादि सूत्रम् अस्माभिः पठिष्यते। अद्य तावत् एतावानेव विषयः अत्र उक्त्वा तत्र एतावन्तमेव विषयम् उक्त्वा उपसंहरामः। मङ्गलं। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इत्येवं समासाश्रयविधिप्रकरणस्य तृतीयः अयं पाठः समाप्तिं गतः। सर्वेभ्यः श्रोतृभ्यः नमः।